अथ सूर्यग्रहणपीडापरिहारस्थोत्रम् योऽसौ वज्रधरो देवः आदित्यानाम् रघुर्वतः सहस्रनयनः सूर्यः ग्रहपीडाम् व्यवोहतु मुखम् यः सर्वदेवानाम् सप्तार्चिरमिदद्युतिः चन्द्रसूर्योपरागः सम्भूताम् अग्निपीडाम् व्यपोहतु यः कर्मसाक्षी लोकानाम् यवो महिषवाहनः चन्द्रसूर्योपरागोत्थाम् ग्रहःपीडाम् व्यपोहतु रक्षोगणाधिपः साक्षात् प्रलयानलसन्निभः उग्रः करालो निरुधिः ग्रहपीडाम् व्यपोहतु नागपाशधरो देवः सदा मकवाह वरुणो जल लोकेशो ग्रहपीडा व्यपोहत यु प्राणो लोका वायु कृष्ण मृग प्रिय चंद्र सूर्यपरागोत्थान ग्रहपीडा व्यपोहत योसौ चंद्र खड़कशूलधरोवर चंद्रसूर्योपरागोत्थ खलु सम्मे व्यपोहत् योऽसौ शूलधरो रुद्रः शङ्करोऽपृषवाहनः चन्द्रसूर्योपरागोत्थाम् दोषम् नाशयतु ध्रुवम् इति शान्तिमन्त्रः इन्द्रानलो दण्डधरश्चरक्षः पाशायुधो वायुग्बीर ईशः कुर्वन्तु सर्वे मम जन्मरक्षा रक्षितसूर्यग्रहणदोषशान्ति इति सूर्यग्रहणपीडा सम्पूर्णम्